श्रीवाराह्यनुग्रहाष्टकम् ईश्वर उवाच मातर्जगद्रचननाटकसूत्रधारः त्वद्रूपमाकलयितुं परमार्थतोऽयम् ईशोऽप्यमीश्वरपदं समुपैति तादृक् कोऽन्यस्तवं किमिव तावकमादधातु नामानि किन्तु गृणतस्तव लोकतुण्डे नाडम्बरं स्पृशति दण्डधरस्य दण्डः यल्लेशलम्बितभवाम्बुनिधिर्यतो यत् त्वन्नाम संस्मृतिरियं ननु न स्तुतिस्ते त्वच्छिन्दनादरसमुल्लसदप्रमेयानन्ददोयात्समुदितः स्फुटरो महर्षः मातर्नमामि सुदिनानि सदेत्यमुं त्वाम् अभ्यर्थयेऽर्थमिति पूरयताद्दयालो इन्द्रेन्दुमौलिविधिकेशवमौलिरत्न रोचिश्च योज्ज्वलितपादसरोजयुग्मे चेतो मतौ मम सदा प्रतिबिम्बिता त्वम् भूया भवानि विदधातु सदोरुहारे लीलोद्धृतक्षितितलस्य वराहमूर्तेः वाराहमूर्तिरखिलार्थकरी त्वमेव प्रालेयरश्मिसुखलोल्लसितावतं सा त्वं देवि वामतनुभागहरा रहस्य त्वामम्बतप्तकनकोज्ज्वलकान्तिमन्तः ये चिन्तयन्ति युवती तनुमागलान्ताम् चक्रायुधत्रिनयनाम्बरपोतृवक्त्राम् तेषां पदाम्बुजयुगं प्रणमन्ति देवाः त्वत्सेवनस्खलितपापचयस्य मातः मोक्षोऽपि यत्र न सतां गणनामुपैति देवासुरोरगणृपालनमस्य पादः तत्र श्रियः पटुगिरः कियदेवमस्तु किं दुष्करं त्वयि मनो विषयं गताय किं दुर्लभं त्वयि विधानवदर्चिताय किं दुष्करं त्वयि सकृत्स्मृतिमागताय किं दुर्जयं त्वयि कृतस्तु दिवादपुंसाम् इति श्रीवाराह्यनुग्रहाष्टकम् सम्पूर्णम्।